धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शताय पुरुषः सतेन्द्रिय आयुष्येवेन्द्रियः प्रतिष्ठति लोका समस्ता सुखिनो भवन्तु काले पर्जन्याः पृथ्वी मे सस्यश्यामलं देशोऽहं क्षोभरहितानं पुण्यश्लोकं वहाम्यहं शतसंवत्सरं दीर्घमायुः नित्यस्वरूपी ट्रस्ट समदिनदिनाभिवृद्धिरस्तु धनकनक वस्तु प्राप्तिरस्तु कीर्ति प्रतिष्ठा योग्यता बल सिद्धिरस्तु पुट्टिनिल्लु आश्रमं दिनदिनाभिवृद्धिरस्तु वंशं वंशाभिवृद्धिरस्तु लोका समस्ता सुखिनो भवन्तु ओम शांति शांति शांति। ధన్యవాదాలు స్వామి. ధన్యవాదాలు. ధన్యవాదాలు సార్. సంతోషం.